व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य सप्तमाध्यायस्य प्रथमपादस्य तत्रापि युवोरनाकौ इति सूत्रस्य व्याख्यानं जायमानं वर्तते। अद्य तावत् अनुनासिकपरत्वासिद्धम् इत्येवं रूपेण यद्वार्तिकं तस्मात् व्याख्यानम् आरभ्यते। भाष्यकारः पूर्वदिने युवोरनाकौ इति चेत् धातुप्रतिषेधः, अत्र युवोः इत्यनेन धातोः ग्रहणं न भवति इत्येव उक्तं वर्तते। यदा अत्र ये धातवः सन्ति तेषु तावत् यु धातुः, तत्र यु धातुः जुगुप्सायां वर्तते। एवमेव तत्र भू धातुः तद्रूपेण तथा नास्ति। तत्र भू इत्यनेन बुग् इति धातुः वुन्द इति धातुः एवं रूपेण तत्र वर्तते, केवलं भू धातुः नास्ति, किन्तु यु इति वर्तते। अतएव भाष्यकारः केवलं यु इत्यस्य उदाहरणं दत्तवान्, युत्वा युतः युतवान् एवं रूपेण। तद्विषये समाधानं दत्तं यत् यतो हि यु इति ग्रहणेन केवलं प्रत्यय घटकस्य यु इत्यस्य ग्रहणं स्यात्, धातोर्ग्रहणं न भवेत् इति कृत्वा धातु प्रतिषेधः वक्तव्यः इति उक्तवान्। एतद्विषये किञ्चित् कैयटोऽपि कथयति। धातु प्रतिषेध इति प्रतीकमादाय कैयटः कथयति। तत्र पूर्वं प्रश्नम् उत्थापयति, ननु अधुनैव उक्तं प्रत्यययोः ग्रहणं पुनः अत्र धातु विषये कथम् अत्र प्रश्नः सञ्जातः यस्य धातोः प्रतिषेधः वक्तव्यः इत्युक्तिः वर्तते भवतः। तदा उच्यते सत्यमुक्तं न तु लभ्यते सामानाधिकरण्येन सम्बन्धसमये वैयधिकरणपक्षाश्रयणस्य अयुक्तत्वात्। यदा सामानाधिकरणेन सम्बन्धः सम्भवः तर्हि वैयधिकरणपक्षस्याश्रयणम् उचितं न भवति। भेदे हि निमित्तनिमित्तिभावः भवति, अभेदे च सम्भवति। भेदे तावत् निमित्तनिमित्तिभावः भवति, किन्तु अभेदे च सम्भवति। तदा यदा अभेदः भवति तर्हि अत्र भेदः कथम् आश्रीयते इति प्रश्नः। अथवा भाष्यकारेण पूर्वं स्वतन्त्रेण उक्तम् इदानीं वार्तिकम् अवतारितम् अतः इति प्रश्नेऽपि कश्चन न दोषः। एतद्विषये नागेशः अपि किञ्चित् कथयति। सः कथयति भेदस्य हि सम्बन्धितावच्छेदकयोः यो विरोधः तज्ज्ञानसापेक्षज्ञानकत्वात्। अर्थात् भेदः यः भवति तर्हि कुत्र भेदः? सम्बन्धितावच्छेदकयोः, अर्थात् उभयोः सम्बन्धिनोः यो भेदः तत्र विरोधः। कथमिति?
तज्ज्ञान सापेक्ष ज्ञानकत्वात् अर्थात तज्ज्ञानम तत्र ज्ञानम अपेक्षते ज्ञान सापेक्ष ज्ञानकत्वात् ज्ञान सापेक्षम तज्ज्ञानम वर्तते अविरोधे संभवति यदा अविरोधः भवति तर्हि विरोधस्य अन्यायत्वात् तर्हि विरोधः न भवेत् इति अयं तत्र अविरोध तत्र विरोधस्य अन्यायत्वात् स न न्यायः अर्थात अत्र विरोधः अत्र न भवितुमर्हति फलतः विरोधाभावात् अत्र भेदोऽपि न भवति तर्हि अस्याम् अवस्थायां प्रत्यययोः ग्रहणम् एव वरं भवति न तु धातोः अतः धातोः प्रतिषेधो वक्तव्यः इत्यस्य आवश्यकता नास्ति अतएव तत्र निषादस्थपतिं याजयेत् इत्यवस्थायां निषादश्चासु स्थपतिः इति निषादस्थपति न तु निषादस्य स्थपतिः इत्येवं रूपेण षष्ठी समासः नास्ति अपि कर्मधारय समासः एव आश्रीयते कथमिति अभेदस्य आश्रयणात् चेत् भेदः स्यात् तर्हि अत्र कर्मधारः नाङ्गीक्रियेत अपि तु अत्र षष्ठी समासः स्वीकृतः स्यात् न च कर्मधारये स्वामिवाचकस्थपति शब्दस्य पूर्णनिपातापत्तिः अत्र एवमपि भवितुमर्हति निषादस्य तत्र स्थपतेः एवं रूपेण अत्र कर्मधारयो भवतु नाम कर्मधारयः किन्तु अत्र स्वामिवाचकः यः स्थपतिः भवति तत्र स्थपति शब्दस्य पूर्णनिपातापत्तिः स्यात् तदा उच्यते एवमपि न भवितुमर्हति राजदन्तादिषु परं राजदन्तः तत्र दन्तानां राजा इति राजदन्तः यथा भवति तथा अत्रापि तत्र स्थपति तत्र अत्रापि स्थपतेः इत्यत्र यदा स्यात् एवं रूपेण तत्र अत्रापि तथैव स्यात् तेन निषादानां स्थपतिः इति निषादस्थपतिः इति रीत्या अत्र स्थपति इत्यस्य पूर्वनिपातः न भवति राजदन्तादिषु परम् इत्यस्य न्याय्यत्वात् एवं वार्तिकमित्यदर्थ प्रतिपादिकं वाक्यम् एवं रूपेण अत्र विचारितम् आसीत् अत्र एकं यद्वार्तिकं भुज्यादीनामपि प्रतिषेधः वक्तव्यः यथा भुज्युः कंयुः संयुः अत्रापि तद्घटकः यु इति वर्तते तात्पर्यं किमिदं वर्तते यत यु वु इत्यनेन प्रत्यययोः ग्रहणं प्रकृत्योः ग्रहणं प्रकृतावपि धातोर्ग्रहणम् अथवा प्रातिपदिकस्य ग्रहणं तत्र धातोः प्रतिषेधो वक्तव्यः इति स्वीकृतः यत् धातोः ग्रहणं न भवति एवमेव भुज्युः कंयुः संयुः इत्यत्र भुज्यादीनां प्रतिषेधो वक्तव्यः पृथक्तया तदङ्गीकरणीयं वा न वा करणीयम् इति प्रश्नः जागर्ति तद्विषये अत्र वार्तिककारः कथयति अनुनासिकपरत्वात् सिद्धम् अनुनासिकपरत्वात् सिद्धमेतत् तात्पर्यं किमस्ति अनुनासिकपरत्व इत्यस्य किं तात्पर्यं भाष्यकारः कथयति अनुनासिकपरयोः युवोर्ग्रहणं न चेतौ अनुनासिकपरौ अर्थात अत्र यु इत्यनेन भू इत्यनेन अनुनासिकपरत्वस्य ग्रहणं करणीयम् तत्र प्रश्नः भवति अत्र अनुनासिकपरौ इत्यस्य किं तात्पर्यं भवति एतद्विषये अत्र तत्र अग्रे विचारः स्वयमेव भाष्यकारः करिष्यति अतः पूर्वं नोच्यते अत्र अनुनासिकपरयोः युवोः ग्रहणं न चेतौ अनुनासिकपरौ अर्थात भुज्युः कंयुः संयुः इत्यत्र या यु वर्तते यु वर्तते सः अनुनासिकपरः नास्ति यद्यपि
यदि अनुनासिक परयोः ग्रहणं तर्हि नन्दनः कारकः इत्यस्य सिद्धिः कथं स्यात्? अत्र यु घटकः उकारः वु घटकः उकारः वा अत्र अनुनासिकः नास्ति, अनुनासिकस्य इति संज्ञा स्यात्। यकारः वकारः इत्यत्र अनुनासिकः इति उच्यते तर्हि अत्र तादृशं किमपि प्रमाणं न दृश्यते इति कश्चन वक्तुम् अर्हति। तत्र भाष्यकारः स्वयमेव समादधाति यत् अत्र न प्राप्नुतः। अत्र योर्णाको इति सूत्रेण अत्र यकारः वकारः अनुनासिकपरः नास्ति, तत्र अत्र न प्राप्नुतः नहि एतां यु शब्द वु शब्दाभ्याम अनुनासिक परं पश्यामः। अत्र नासिक परत्वं नास्ति। तदा उच्यते अनुनासिक परत्वात् इत्यस्य तात्पर्यं किमस्ति? तदा उच्यते अनुनासिक परत्वात् इति नैवं विज्ञायते अनुनासिकः परः आभ्याम्। आभ्याम यकार वकाराभ्याम परः यः अनुनासिकः अतः आभ्याम यु शब्द वु शब्दाभ्याम परः अनुनासिकः। तर्हि अत्र किं तौ इमौ अनुनासिक परौ ताभ्यां तौ इमौ नासिक परौ नासिक परत्वात् एवं नास्ति विग्रहः। तर्हि किं कथं तर्हि एतस्य विग्रहः स्यात्? उच्यते अनुनासिकः परः आभ्यां तौ अनुनासिक परौ अनुनासिक परत्वात् अतः अनुनासिकः परः अनयोः तौ इमौ अनुनासिक परौ। अर्थात एवं विग्रह भवति अनुनासिकः परः अनयोः तौ इमौ अनुनासिक परौ अनुनासिक परत्वात्। तत्र किं तात्पर्यं नासिकः परः अनयोः? अर्थात अवयवान्तरापेक्षया लब्ध परव्यपदेशः अवयव एव अनुनासिकः आश्रियते नान्यः। तात्पर्यं किमस्ति? अनुनासिकः परः अनयोः यु वु इत्यनयोः अनुनासिकः परः अर्थात अनुनासिकः वर्णः तत्र परः अवयवत्वेन स्थितः ययोः वु इत्यनयोः तौ इमौ अनुनासिक परौ। अत्र यु इत्यत्र अनुनासिकः भवति यकारः वकारः सः परः अवयवत्वेन स्थितः तथा भूतः अत्र यु इति वु इति एवं रीत्या अनुनासिक परो यु इति भवतः। तत्र अनुनासिक परत्वात् एतस्य तात्पर्यं भवति। यदि अनुनासिक परयोर्ग्रहणम् अर्थात चेत अत्र युकार यु घटकस्य एवं तत्र भवति अनुनासिकः यु घटकः उकारः वु घटकः उकारः परः पश्चात वर्तते अनयोः युवनयोः असौ अनुनासिकपुर इति चेत एवं उच्यते। तर्हि अत्र यु घटकस्य उकारस्य वु घटकस्य उकारस्य इति संज्ञा प्राप्नोति। यदि अनुनासिकात् परयोः ग्रहणम् इति संज्ञा प्राप्नोति। तत्र को दोषः? भवतु इति संज्ञा। तदा उच्यते तत्र ङीं नुमोः प्रतिषेधः। ङीं नुमोः प्रतिषेधः वक्तव्यः। ङीं नुमोः प्रतिषेधः वक्तव्य इत्यस्य किं तात्पर्यम्? अर्थात नंदनः कारकः नंदनाकारिका अत्र उगिद लक्षणौ ङीप् प्रत्ययः नुमागमश्च प्राप्नुतः। अत्र एवं अत्र उच्यते अत्र ङीप् इत्यस्य प्राप्ति स्यात् उगितत्वात्। उगितस्य इति सूत्रेण अत्र ङीप् स्यात् नंदनी इति स्यात् कारिकी इति स्यात्। एवं उगित्यां सर्वस्थाने च धातोः इति सूत्रेण अत्र नुमागमः स्यात्।
एवं रूपेण अत्र दोषः भवति। अत्र एतद् विषये एकः विचारः आयाति। यथा अत्र कश्चन कथयति कति आम्रवृक्षाः भवद्गृहे वर्तते। सः उत्तरति षट्कोविदारक वृक्षाः मम गृहे वर्तन्ते। तस्यैव विषये अत्र भाष्यकारस्य एव इयम् उक्तिः वर्तते, आम्रान् पृष्टे कोविदारान् आचष्टे। तो अत्र प्रश्नः भवति, अत्र संज्ञा कथं न भवति? इत संज्ञा विषयस्य उत्तरं विहाय तत्र ङीं नुमोः प्रतिषेधः वक्तव्यः उगिच्चे स्यात्। अत्र उकारस्य संज्ञा चेत् स्यात् तर्हि ङी प्रउगितस्य इति ङी प्रत्ययः उच्चां श्रवणसानित धातुः इति नुमागमः भवति। तन्न भवेत्। एतदर्थम् अत्र एतस्य प्रतिषेधः करणीयः। ङुं नुमोः ङीं नुमोः तदा उच्यते धात्वन्तस्य च प्रतिषेधः वक्तव्यः। अर्थात धातु घटकः अन्ते वर्तते तत्र प्रतिषेधः वक्तव्यः। यदा अत्र दीवु धातु सिबु धातु दीवु क्रीडा विजिगीषा इत्यनेन रूपेण दीवु इति धातुः पठितः, एवं सिबु इति धातुः पठितः। एतस्य प्रतिषेधः अर्थात तद् घटकस्य वु इत्यस्य स्थाने अत्र युवोरनाको इति सूत्रेण अकिति आदेशः न भवेत्। तदा उच्यते तत्र तु एव न भवतु। कथमिति? षित् टित् करणं तु ज्ञापकम् उगित कार्याभावस्य। तात्पर्यं किं वर्तते? यतो हि अत्र धात्वन्तस्य प्रतिषेधः वक्तव्यः। तत्र एतद् विषयते षित् टित् करणं तु ज्ञापकम् उगित कार्याभावस्य। अर्थात् उगित कार्यं न भवतु। कथं न भवति? षित् टित् करणं तु ज्ञापकं भवति। कथं कुत्र षित् भवति कुत्र टित् भवति तद्विषये अत्र उच्यते। यथा शिल्पिनि शुन्, शिल्पिनि शुन् इत्यत्र शुन् इति कथितं। तत्र षकारः किमर्थः? षित् गौरादिविषय इति सूत्रेण तत्र प्रत्ययविधानार्थः। एवं टिट् ट्युलौ तुट् च इत्यत्र टित् ग्रहणं कृतं वर्तते। किमर्थं टित् ग्रहणं वर्तते? तत्रापि टिट्टाण् इति सूत्रेण ङि प्रत्ययविधानार्थः। तर्हि अत्र टित् ग्रहणं यत् कृतं तेन ज्ञायते अत्र गुघटकस्य उकारस्य इति संज्ञा न भवति। अनेन तत्र तद् ज्ञापयति आचार्यः न युवयोः उगित कार्यं भवति। युगित कार्यं न भवति। इति संज्ञा तु भवति किन्तु उगित कार्यं न भवति इत्यर्थः इति ज्ञापयति। कथं कृत्वा ज्ञापकम् इति प्रश्नः भवति। तत्र उच्यते षिटित्करणे एतत् प्रयोजनं षिट्टितः इति ईकारः ईकाराणां ङीं ङीस् इत्यादि प्रत्ययः भवेयुः। यदि च अत्र उगित कार्यं स्यात् षिट्करणम् अनर्थकं स्यात् पश्यतु आचार्यः न युवोः उगित कार्यं भवति इति युः इति शब्दौ षिट्टितौ करोति। एवं भाष्यकारः अत्र ब्रवीति। तदा उच्यते न वा षित्करणं ङीषु ङीष विधानार्थम्। अत्र षित्करणं ङीष विधानार्थं नास्ति इति वार्तिकम्। तस्य व्याख्यानं करोति भाष्यकारः। नैतत् अस्ति अर्थात् किरणं ज्ञापकं न भवति। अस्ति हि अन्यत् एतस्य वचने प्रयोजनम्। अन्यत् प्रयोजनं भवति। किं प्रयोजनं भवति? षित्करणं ङीष विधानार्थम्। षित्करणं यद् वर्तते तत्र ङीष प्रत्ययस्य विधानार्थं न तु ङीप विधानार्थम्। षित्करणं क्रियते ङीष विधानार्थम्। षित इति ङीष यथा स्यात् षित् गौरादिविषये ङीष प्रत्ययो भवति।
एवं टित्करणस्य प्रयोजनं नास्ति। टित्करणं किमर्थं वर्तते? अनुपसर्जनार्थं टित्करणं वर्तते, अनुसर्जनस्य न भवेत्। तत्र टित्करणे पि अन्यत् प्रयोजनमस्ति। किम्? अनुसर्जनात् टितः ईकारो यथा स्यात्। टितः अनुसर्जनात् भवति, उगितः उपसर्जनात् अनुसर्जनात् च भवति। तर्हि अत्र किं करणीयम्? तदा उच्यते एवं तर्हि प्रतिषेधात् टापो बलीयस्त्वम्। प्रतिषेधात् अत्र टापः बलवान् भवति। प्रतिषेधात् टापः बलीयस्त्वं भविष्यति। कथं बलीयस्त्वं भविष्यति? बलीयस्त्वं नाम विप्रतिषेधे परं कार्यम् इति कृत्वा तत्र परत्वात् बलवत्वं तस्य भवति। टापः अवकाशः भवति खट्वा माला, ङीपः अवकाशः भवति गोमती यवमती, उगितश्चत्र ङीप् भवति। अत्र नन्दनाकारिकत्र उभयोः प्राप्तिर्भवति। टापः प्राप्तिर्भवति, ङीपः प्राप्तिर्भवति, परत्वात् तत्र टाप् भवति। तदा उच्यते भवतः एतत् कथनं यद् वर्तते यत् परत्वात् तत्र टाप् स्यात् तदपि नोचितम्। कथमिति? नैषयुक्तः विप्रतिषेधः। यः विप्रतिषेधः भवतः उचित कथितः सः न भवितुमर्हति। विप्रतिषेधे परम् इत्युच्यते। अत्र भिन्ना स्थितिः। पूर्वं टाप् वर्तते, परः ङीप् भवति। तर्हि परत्वात् टाप् कथं भवति विप्रतिषेधे परं कार्यमिति नियमात्। तदा उच्यते ङीपः परः टाप् करिष्यते। अत्र ङीपः परः टाप् करिष्यति अर्थात् तथा उपदेशः अस्माभिः करणीयः स्यात् येन टाप् परः स्यात्। तदा उच्यते एतत् कथं भवितुमर्हति? इत्थं विधाने सति सूत्राणां यः क्रमः सः भङ्गः स्यात्, सूत्रविपर्यासः कृतो भवति। तर्हि किं करणीयं? तदा तर्हि एवं तर्हि उगितः ङीप् भवति इत्यत्र अतश्च टाप् इत्यनुवर्तते। अजाद्यतश्टाप् इत्यस्मात् सूत्रात् उगितस्य सूत्रते तत्र अतश्टाप् अर्थात् अकारान्तात् स्त्रियां द्योते टाप् भवति इत्यपि उच्यते। तो अनया रीत्या अत्र उतसूत्र यदा अतश्टाप् इत्यस्य अनुवृत्तिर्भवति तत्र परत्वं तस्य स्यात्। तर्हि परत्वात् तत्र टाप् स्यात्। एतत् नन्दनाकारिका इत्येव भवति, न तु नन्दनीकारिकी इति। तदा उच्यते एवं तर्हि तत्र एवमपि अकारान्तात् उगितः इहैव स्यात्। अकारान्त उगितः इत्यैव स्यात्, अन्यत्र नन्दनाकारिका इत्येव स्यात्। गोमती यवमती इत्यत्र न भवितुमर्हति उक्तस्य इति सूत्रेण। तर्हि किं करणीयं? तदा उच्यते एवं तर्हि सम्बन्धानुवृत्तिः करिष्यते। सम्बन्धस्य अनुवृत्तिर्भवति। अजादितश्टाप् ऋण्येभ्यो ङीप् अतश्टाप् उगितश्च एवं क्रमः भवति सूत्राणां। पूर्वम् अजादितश्टाप्, अनन्तरं ऋण्येभ्यो ङीप्, अनन्तरम् अतश्टाप्, अनन्तरम् उगितश्च। ङीप् भवति अतश्टाप् अर्थात् ऋण्यन्तात् अजन्ता तत्र अजादिगण पठितेभ्यः अदन्तेभ्यः स्त्रियां द्योते टाप् भवति। ऋदन्तेभ्यः नान्तेभ्यः स्त्रियां द्योते ङीप् भवति। एवं अदन्तेभ्यः अत्र टाप् भवति। अनन्तरम् उगितश्च उगिदन्तात् स्त्रियां द्योते ङीप् भवति। पुनः अतश्टाप् तत्रापि उगित्स्वपि यः अदन्तः तस्मात् स्त्रीत्वे द्वेत्वे अत्र टाप् भवति। एवमेव वनोरच वन्नन्तात् ङीप् भवति, उगितश्च टाप् भवति। एवं पादोन्यतरस्यां ङीप् भवति, उगितः अतः टाप् भवति। ततः रिचि इति रिचि च टाप् भवति। एवं उगितः अतः इति निवृत्तं भवति।
तस्य अर्थः किं स्यात्, कः स्यात्? तत्र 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 अयमपि अर्थः यत्र दुष्टाग्रहणं न कर्तव्यं भवति प्रकृतम् अनुवर्तते। अर्थात् अत्र वारद्वयं टापग्रहणस्य आवश्यकता भवति। अजातष्टाप् सूत्रादेव अतष्टाप् इत्यस्य अनुवृत्तिः स्यात्। तदा उच्यते यत् सिद्ध्यत्येवं यत्तु इदं वार्तिकारः पठति, सिद्ध्यत्येवं यत्तु इदं वार्तिककारः पठति। अत्र एवं भवति, तत्र एवं रीत्या सिद्धः भवितुमर्हति, किन्तु वार्तिकारः यत्तु इदं वार्तिकारः पठति विप्रसेधात् टापु बलीयस्त्वम्, एतस्य संग्रहः कथं भवितुमर्हेत्? विप्रसेधात् टापः बलीयस्त्वम् इति एतत् असंगृहीतं भवति। तदा उच्यते एवं नास्ति भो, एतदपि संगृहीतं भवति। कथं संगृहीतं भवति? तात्पर्यं वर्तते विप्रतिषेधे परं कार्यम् इति सूत्रे भाष्यकारः परशब्दः परत्ववाची नास्ति, अपि तु इष्टवाची वर्तते। विप्रतिषेधे परं कार्यम् अर्थात् विप्रतिषेधे सति यदिष्टं तत् कार्यं भवति। तदिष्टं यत् कार्यं तत् पूर्वमपि भवितुमर्हति, परमपि भवितुमर्हति। विप्रतिषेधे इष्टं यत्र परशास्त्रं वर्तते तस्य बलीयस्त्वं भवति चेत् पूर्वशास्त्रं वर्तते तस्य बलीयस्त्वं भवति, यत्र पूर्वशास्त्रं वर्तते तस्य बलीयस्त्वं भवति। अतः अत्र विप्रतिषेधे परं कार्यम् अर्थात् इष्टं कार्यम्, इष्टमत्र पूर्वं कार्यं वर्तते, तेन पूर्वं कार्यम् अजातष्टापि सूत्रेण टाप् प्रत्ययः स्यात् इति भाष्यकारस्य सम्मतिः। इष्टवाची परशब्दः विप्रतिषेधे परम् अर्थात् यद् इष्टं तद् भवति इत्यर्थः। तो एवं रीत्या अत्र टाप् भविष्यति स न भवेत् इति कृत्वा युवु इत्यत्र अनुनासिकत्वग्रहणं यद्यपि भवति किन्तु तस्य लोपः न भवति, इति संज्ञा न भवति इति अनेन सिद्ध्यति। तात्पर्यं किम्? युवु इत्यत्र अनुनासिकः यकारः वकारः नास्ति, अपि तु उकारः वर्तते अनुनासिकः। अतएव अनुनासिकः परः अनयोः, अनयोः युवु इत्यनयोः। तत्र अवयवत्वेन परः पश्चात् स्थितः यः अनुनासिकवर्णः तद् घटितः अयं यु इति शब्दः, वु इति शब्दः, तयोः स्थाने क्रमशः अन अक इत्येतौ आदेशौ भवतः इति एवं रूपेण अत्र सिद्ध्यति। अग्रे तावत् उच्यते धात्वन्तस्य चार्थवत् ग्रहणात्। यः तत्र प्रश्नः समागतः यत् धात्वन्तस्य प्रतिषेधो वक्तव्यः, दिवु सिवु इत्येवं रूपेण तत्र कथितं वर्तते, तर्हि तस्य समाधानं किं भवति? उच्यते अत्र युवु इति अर्थवतः ग्रहणं भवति। दिवु सिवु इत्यत्र यः तद् घटकः सिवु घटकः यः वु इति, दिवु घटकः यः वु इति, सः अनर्थकः। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा वर्तते। तो अत्र अर्थवतो युवोर्ग्रहणं भवति। अत्र धात्वन्त रूपेण दिवु सिवु इत्यत्र प्राप्तः यः वु इति शब्दः सः अनर्थकः, समुदायः अर्थवान् भवति, समुदाय से एक देशः अनर्थकः भवति इति सिद्धान्तः। न च धात्वन्तः अर्थवान् इति एवं रूपेण एतस्य अत्र विचारः तत्र संजातः। अग्रे पुनः अपि तत्र विचारः भवति। नुम् विधौ झलग्रहणम् भवतः यदुक्तं वर्तते उदितां सर्वस्थाने च धातोः इति सूत्रेण अत्र नुम् स्यात्, अथवा नपुंसकस्य झलच इति सूत्रेण नुम् स्यात्। मुगितचाम् इति तत्र उच्यते नुम् विधौ झलग्रहणं करणीयम्। झलन्तस्य उगितः नुमागमः इष्यते। उदितां सर्वस्थाने च धातोः यः झल एवं रूपेण सूत्रस्य स्वरूपं स्वीकरणीयम्। तच्च अवश्यं कर्तव्यम्, अर्थात् तद् झलग्रहणं करणीयमेव एवं रूपेण अत्र भाष्यकारः कथयति। अग्रे तावत् पुनः विचारः भवति अत्र लिंग विशिष्ट प्रतिषेधार्थम्।
प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणं भवति इति यथा इह भवति गोमान यौवान एवं गोमती यौमती इत्यत्रापि स्यात्। अर्थात यदा प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इत्युच्यते तर्हि उगितस्य इति सूत्रेण अत्र यथा अत्र गोमत शब्दः यवमत शब्दः गृह्यते तेन गि विसति तावत् गोमति यवमति इति प्रयोगो सिद्ध्यतः। किन्तु यदा प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति परिभाषा वर्तते तर्हि उगितस्य इति सूत्रस्य पुनः गोमती शब्दात् यौमती शब्दात् प्राप्ति स्यात्। कथम् इति प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति रीत्या अत्र प्रातिपदिक रूपेण गोमति इति पदेन यथा गोमति इति शब्दस्य ग्रहणं भवति उगितत्वेन तथैव लिंगबोधक प्रत्यय विशिष्टस्य गोमति इति शब्दस्य यौमति इति शब्दस्यापि ग्रहणं भवितुमर्हेत् इति प्रश्नः जागर्ति। तद्विषये अत्र कथयति वार्तिककारः लिंग विशिष्ट प्रतिषेधार्थम् अत्र प्रयत्नः करणीयः। प्रातिपदिक लिंग विशिष्टस्य ग्रहणं भवति यथा इह भवति गोमति गोमान यौमान इति एवं गोमति यौमति इत्यत्रापि स्यात्। तदा उच्यते अयि भो सर्वत्र लिंग विशिष्टस्यापि ग्रहणं न भवति न वा विभक्तो लिंग विशिष्टाग्रहणात् एतत् न वक्तव्यम्। किं कारणं? विभक्तो लिंग विशिष्टाग्रहणात् विभक्ति विषये लिंग विशिष्टस्य ग्रहणं न भवति। विभक्तो लिंग विशिष्ट ग्रहणं न इत्येषा परिभाषा अत्र करणीया। तत्र प्रश्नः भवति कः पुनः अत्र विशेषः? एषा वा परिभाषा क्रियेत झल ग्रहणं वा? अर्थात् तत्र उगित्यां सर्वसामान्य धातोः इत्यत्र उगितत्वेन गोमती इति शब्दस्य अथ च तत्र यौमती इति शब्दस्य ग्रहणं न भवेत्। किन्तु अत्र विशेषः कः? एषा यदहमत्र परिभाषा एवं करणीया वा अथवा उच्चां सर्वसाने धातो झल इति सूत्रं वा करणीयं? किं करणीयम् अत्र? तदा उच्यते अवश्यम् एषा परिभाषा कर्तव्या। अर्थात् विभक्तो लिंग विशिष्टाग्रहणं लिंग विशिष्ट ग्रहणं न अथवा लिंग विशिष्टाग्रहणम् इत्यपि स्वरूपं परिभाषा भवितुमर्हेत्। अतः एषा परिभाषैव कर्तव्या। किमर्थम्? बहूनि एतस्याः परिभाषायाः प्रयोजनानि। एतस्याः परिभाषायाः अनेकानि प्रयोजनानि सन्ति। तेषां प्रयोजनानां सिद्धे एषा परिभाषा कर्तव्या। तत्र प्रश्नः भवति कानि तानि प्रयोजनानि यदर्थम् एषा परिभाषा करणीया भवति? तद्विषये उच्यते प्रयोजनं शुनः स्वरे। शुनः इत्यत्र श्वन शब्दस्य स्वरे कर्तव्ये अत्र लिंग विशिष्ट परिभाषायाः ग्रहणं विभक्तो लिंग विशिष्टा ग्रहणम् इति परिभाषायाः स्वरूपं भवति। यथा इह भवति शुना शुने शून्या शून्या इत्यत्रापि स्यात्। अर्थात् अत्र श्वन इति शब्दः यदा टा इति भवति श्वयुमगुणा मत्तते इति सूत्रेण तत्र संप्रसारणाधिकारे कृते सति शुना इति रूपं सिद्ध्यति। ङे विभक्तौ शुने इति रूपं सिद्ध्यति। अत्र किं भवति? अत्र तदा उच्यते अत्र स्वरे कर्तव्ये यथा अत्र शुना शुनै इत्यस्य ग्रहणं भवति तथैव शून्या शून्यै इत्यत्रापि प्राप्नोति। एवं यूनः संप्रसारणे प्रयोजनं भवति। यथा इह भवति यूनः पश्य इत्यत्र एवं युवती ही पश्येत् इत्रापि संप्रसारणस्य प्रसक्तिः स्यात्।
एवमेव उदितां नुम धातु नुम विधौ उदितां नु विधौ प्रयोजनं भवति। यथा इह भवति गोमान् यवमान् अत्र नुमागमः भवति उदितां सर्वस्थाने च धातु इति सूत्रेण। एवं गोवती यवती तत्रापि स्यात्। एवं अनुडहश्चां विधौ यथा अनुडुः इत्यत्रापि यथा आम भवति चतुर्णोढो रामुदात्तः इति सूत्रेण, तथैव यथा अत्र अनड्वान् इत्यत्र आमागमः भवति एवं अनुडिः इत्यत्रापि स्यात्। तत्र किन्तु अनड्वाहि इति रूपं न भवति, अनुडुः इत्येव भवति। तदा उच्यते भवतु अनड्वाहि इति रूपं भवति। कुत्र भवति अन्येन यत्नेन, अर्थात् उद्जां सर्वं स्थाने च धातु इति सूत्रेण तत्र नुमाग तत्र अन्य चतुरनुहो रामुदात्त इति सूत्रेण न भवति, अपि तु आम् अनुडः स्त्रियां वा इत्यत्र भवति अनेन। तदा लिंग विशिष्ट ग्रहणात् ईकारान्तस्यापि प्राप्नोति, अनड्वाहि इत्यत्रापि प्राप्नोति या अनुडुः इत्यत्रापि प्राप्नोति। एवं अपरं प्रयोजनं वर्तते पथिमथो रात्ते। अत्र पथिमथो यथा पथिमति रुक्षामात् सूत्रेण अत्र आत्वं भवति। यथा अत्र पन्थाः मन्था इत्यत्र भवति तत्रैव गीपि सति अत्र पथिमथि इत्यत्र प्राप्नोति। एवं न तत्र अत्र लिंग विशिष्टा विभक्तो लिंग विशिष्टा ग्रहणम् इति रीत्या अत्र न भवति। एवं न केवलः पथि शब्दः स्त्रियां वर्तते, उपसमस्तः तर्हि वर्तते सुपथि। तात्पर्यं किं वर्तते, अत्र पथि शब्दः केवलं न केवलः पथि शब्दः स्त्रियां वर्तते, पथि शब्दः केवलं स्त्रियां न वर्तते, अपि तु सर्वत्र वर्तते। उपसमस्तस्तर्हि वर्तते सुपथि इति। अत्र उपसमस्त इति शब्दस्य किं तात्पर्यम्? उपसमस्त शब्दोऽपि समस्तवाचकः भवति। प्रश्नः भवति पथि शब्दस्य पथिन शब्दस्य प्रयोगः केवल पुल्लिंगे दृश्यते, स्त्रीलिंगे तो नहीं दृश्यते। पन्थाः पन्थानो पन्थान इत्येव भवति, पथि पथ्यौ पथ्या इति तु न भवति कुत्रापि। तर्हि भवान् कथं कथयति पथि शब्दस्य तत्र पथिमति इत्यत्र प्राप्नोति, पथिम् इत्यत्र प्रयोगः एव नास्ति। तदा उच्यते भवतु न उपसमस्तः तर्हि वर्तते। उपसमस्तानां समस्तः, उपसमस्त शब्दः समस्त शब्दः पर्यायवाचिनौ भवतः। अत्र कथयति नागेशः समस्त पर्यायोऽयम्। तर्हि सुपथि इति भवति। शोभनाः पन्थानः यस्यां नगर्यां सा नगरी सुपथि इति भवति। एवं रूपेण तत्र भवितुमर्हति। अपि च पुंसो शुड् विध सुङ् विधौ, पुंसो सुङ् विधौ प्रयोजनं पुंस शब्दात् तथा असुङ् भवति। यथा इह पुमान् इत्यत्र भवति एवं पुंसि इत्यत्रापि स्यात्। तदा उच्यते अयि भो पुंसि इति प्रयोगः कथं भवति? एतद् भवतः कथनम् उचितं नैव दृश्यते। तदा उच्यते न केवलः पुं शब्दः, केवलः एकाकी स्वतन्त्रः पुं शब्दः स्त्रियां न प्रयुज्यते। पुमान् पुमांसौ पुमांसः इत्येव प्रयोगः दृश्यते। तत्रापि भाष्यकारः कथयति भवतु नाम केवलः पुं शब्दः स्त्रियां न दृश्येत, तथापि उसमस्तः तर्हि वर्तते सुपुंषि। शोभनाः पुंसाः शोभनाः पुमानः पुमांसः क्षमतां शोभनाः पुमांसः यस्यां नगर्यां सा नगरी सुपुंसी इति भवति। तत्र प्रयोजनं भवति। एवं सख्योर्णित्वानगौ सख्युः णित्वानगौ प्रयोजनं सख् शब्दात् अत्र यथा णिद्वद्भावो भवति एवं अनगादेशः भवति, तत्प्रयोजनमत्र वर्तते। कथमिति
यथा इह भवति सखा सखायो सखाय इत्यत्र भवति णिद्वद्भावः सखा इत्यत्र अनङ् भवति सखायो सखाय इत्यत्र णिद्वद्भावः भवति एवं सखी शब्दादपि तथैव स्यात् सखी सख्यौ सख्य इत्यत्र प्राप्नोति किन्तु विभक्तो लिंग विशिष्टाग्रहणं या विभक्तो लिंग विशिष्ट ग्रहणं न इति परिभाषा सत्वात् एते दोषाः न भवन्ति एवमपि अपरं प्रयोजनं तत्र दीयते भवद् भगवदघवतामोद्भावे भवत् शब्दः भगवत् शब्दः अघवत् शब्दः एतेषाम् अत्र ओद्भावे प्रयोजनम् ओत् तत्र भवति भवत् शब्दात् ओत् सत्वे भो इति भवति भोः एवं भगवत् शब्दात् भगोः इति भवति अघवत् शब्दात् अघो इति भवति तो यथा अत्र भवत् शब्दात् भगवत् शब्दात् अघवत् शब्दात् ओद भावे सति भो भगो अघो इति प्रयोगः सिद्ध्यन्ति एवमेव भवती शब्दात् भगवती शब्दात् अघवती शब्दात् इत्यादि भवितुमर्हति किन्तु यदा वयं विभक्तो लिंग विशिष्टाग्रहणम् एषा परिभाषा अङ्गीक्रियते तर्हि एते दोषाः न भवन्ति अतएव भाष्यकारः कथयति एतानि अस्याः परिभाषाः प्रयोजनानि यदर्थम् एषा परिभाषा कर्तव्या एतस्यां सत्याम् अत्र झल ग्रहणेन प्रयोजनं नास्ति अर्थात् विदितां श्रवणस्थाने च धातोः झल एवं रूपेण सूत्रस्वरूपं नाङ्गीकरणीयम् इत्येवं रूपेण अत्र विचारः अत्र कृतः वर्तते भाष्यकारः एतानि यानि प्रयोजनानि परिभाषायाः दर्शितानि तेषां विश्लेषणं करोति भाष्यकारः तदेतत् अनन्यार्थं झल ग्रहणं कर्तव्यं नु प्रतिषेधो वा वक्तव्यः अत्र तदेतत् अनन्यार्थम अर्थात यत्र एषा एतस्याः परिभाषायाः प्रवृत्तिर् न भवति तदर्थं तत्र झल ग्रहणं करणीयम् एवं नु प्रतिषेधो वा वक्तव्यः भाष्यकारः कथयति उभयं न वक्तव्यम् उभयो कथनस्य आवश्यकता नास्ति उपरिष्टात् झल ग्रहणं करिष्यते तत्पुरस्तात् अपकृष्यते उपरिष्टात् इत्यर्थः पूर्व सूत्रे नपुंसकस्य झलचः तो नपुंसकस्य झलचः इत्यत्र झल ग्रहणं क्रियते एव तो नपुंसकस्य झलचः यत्र नुं ग्रहणं क्रियते तस्मादेव अत्र उगितां श्रवणस्थाने धातोः इति सूत्रे झल ग्रहणस्य अनुवृत्तिः स्यात् पृथक्तया तत्र प्रयोजनं नास्ति झल ग्रहणस्य इति पूर्वसूत्रस्य तात्पर्यं वर्तते उपरिष्टात् झल ग्रहणं क्रियते तत्पुरस्तात् अपक्रक्षते तस्मादेव अपकर्षणं भविष्यति तथा उच्यते एवमपि सूत्र विपर्यासः स्यात् विपर्यासः कृतो भविष्यति कथं तत्र भवितुमर्हेत् पुरस्तात् अपकृष्यते इति भवान् वदति अत्र कथं भवितुमर्हति तात्पर्यमेवं भवति अत्र ध्यानं देयं तावत् स्वरूपं कीदृशं वर्तते अत्र तत्र स्वरूपस्य या स्थितिः तद्विषये वयं विचारयामः कीदृशी अत्र तत्र सूत्राणां स्थितिः वर्तते तयैव रीत्या अत्र समाधानमपि तथैव भवितुमर्हति यतो हि अत्र नपुंसकस्य झलचः इति यत् सूत्रं वर्तते
तत्सूत्रम तावत सप्तमाध्यायस्य प्रथमपादस्य 72तमं सूत्रं वर्तते। नपुंसकस्य झलचः इति सूत्रमस्ति। एवमेव अत्र सप्तमाध्याये एव अत्र अनन्तरं युजेरसमास इति सूत्रम्, अनन्तरं नपुंसकस्य झलचः इति सूत्रम्। तर्हि पुरस्तात् अनुवृत्ति स्वरूपं कथं भवितुमर्हेत् इति धिया अत्र प्रश्नः। यतो हि नपुंसकस्य झलचः इति सूत्रम् उदितां श्रवणस्थाने च धातुः इति पश्चात् वर्तते। तर्हि अत्र कथं तत्र समाधानं भवितुमर्हति इति धिया अत्र प्रश्नः। भवान् कथे उपरिष्टात् झल ग्रहणं क्रियते तत्पुरुषात् अपकृष्यते। एतस्य तात्पर्यं किं वर्तते? उपरिष्टात् इत्यस्य इतः पूर्वम्, अर्थात् नपुंसकस्य तत्र क्षमतां तत्र उदितां श्रवणस्थाने च धातुः इत्यस्मात् तत्र कथम् अत्र स्यात् इति प्रश्नः जागर्ति। तत्र उपरिष्ट्यात् तत्पुरस्तात् इति पदद्वयम् अत्र दत्तं वर्तते। अनयोः तात्पर्यम् अत्र विचारणीयमस्ति। उपरिष्टात् इत्यस्य भवति यद्यपि उपरिष्टात् इत्य विषये अधस्तात् इति वक्तव्यम्। उपरिष्टात् इत्यस्य झलग्रहणं के तत् पुरस्तात् अपकृष्यते। अत्र उपरिष्टात् इति शब्दः पुरस्तात् इति शब्दः शब्दद्वयम् अत्र दत्तं वर्तते। तत्र किं तात्पर्यम् एतस्य भवति? तदा उच्यते भाष्यकारस्य तात्पर्यम् इदं वर्तते यत्र नपुंसकस्य झलचः इति सूत्रे झलग्रहणं नाङ्गीक्रियते, अपितु उदितां श्रवणस्थाने च धातोः इति सूत्रे एव झलग्रहणं क्रियते इति उपरिष्टात् झलग्रहणं क्रियते। तो तज्झलग्रहणं कथं क्रियते? तत्पुरस्तात् अपकृष्यते। अर्थात तत्र उदितां श्रवणस्थाने च धातोः इति सूत्रे ततः पूर्वं ततः पश्चात् यत् सूत्रं वर्तते नपुंसकस्य झलचः, तस्मात् सूत्रात् झलग्रहणम् अपकृष्यते इति तात्पर्यम् एतस्य वर्तते। एवमेव अत्र भाष्यकारः तत्र योग विभागम् आश्रितवान्। तत्र कथयति यतो हि यदा एवं स्यात् सूत्र विपर्यासः स्यात्। सूत्रग्रहणं सूत्रस्य क्रमः भगवता पाणिनिना कृतः वर्तते, सः क्रमः भङ्गः स्यात्। तर्हि उच्यते अत्र योग विभागः करिष्यते। युगतां श्रवणस्थाने धातोः इति प्रथमः योगः। द्वितीयः योगः युजेरसमासे। तृतीयः योगः नपुंसकस्य इति। तस्य अर्थः भवति नपुंसकस्य नुम् भवति। अनन्तरं झल इति, झलः इति अर्थात् झलन्तस्य नुम् भवति। तथा भवति अचः इति, अजन्तस्य च नपुंसकस्य नुम् भवति। तात्पर्यम् इदमस्ति यत्र उदितां श्रवणस्थाने च धातुः इति सूत्रं युजेरसमासे इति सूत्रं यादृशं वर्तते तादृशमेव तत्सूत्रस्य स्वरूपम् उभयोः स्यात्। नपुंसकस्य झलचः इत्यत्रैव योग विभागः भवति। नपुंसकस्य इति झलः इति अचः इति। तेन नपुंसकस्य नुम् भवति इति नपुंसकयोगस्य अर्थः। झलः इत्यस्य झलन्तस्य तत्र नपुंसकस्य नुम् भवति। अचः इत्यस्यापि अजन्तस्य नपुंसकस्य नुम् भवति। इत्येवं स्वरूपम् आयाति। तदा उच्यते भवतु नाम यद्यपि तावत्
एतत् उगित कार्यं परिहृतम् बहुत नागुत कार्यं तत् परिहृतं स्यात् जलं तस्य अभावात् तत्र गोमती इत्यत्र एवमेव यौमती इत्यत्र न दोषः स्यात् जलं तत्त्वाभावात् तर्हि अत्र अन्यत्र अत्र दोषः भवति शातनितरा पातनितरा अत्र उगितोः नद्या घादिषु ह्रस्वो भवति अन्यतरसां ह्रस्वत्वं प्रसज्यते शातिनीतर शातिनी शब्दः पातिनी शब्दः अत्र तर प्रत्ययः अत्र ह्रस्वः भवति अत्र यतो हि अत्र शात धातु पात धातु करणे तत्र करणे अर्थे ल्युट् प्रत्यय कृते सति गौरादिषु सिद्ध गौरादिभ्यश्च इत्यत्र गौरादिषु पाठं भक्त्वा अत्र ङीष् प्रत्ययः भवति अत्र ह्रस्वः भवति घ प्रत्यान्तं मत्वा तेन शातनितरः पातनितरः अत्र भवति उगितो नद्या घादिषु ह्रस्वो भवति इति अन्यतरसां ह्रस्वत्वम् अत्र प्रसज्यते इष्यते नित्यं स्यात् तदर्थम् अत्र अयं दोषः अपरः प्राप्नोति तदा उच्यते उगितो या नदी एतद् विज्ञायते अर्थात् उगित प्रत्यान्तः या नदी संज्ञकः भवति तस्मात् परः यः घो संज्ञकः प्रत्ययः तस्मिन् प्रत्यये परे ह्रस्वः भवति एतद् विज्ञायते उगिता एषा नदी उगित एषा नदी तो अत्र उगितो या परा नदी इति तत्र अर्थः क्या स्यात् अत्र उगितः एषा नदी उगितः परा एषा नदी एवं भवेत् उगितो वा या परा तो अत्र कश्चन दोषः भवति तर्हि सः दोषः अत्र विचारणीयः तदा उच्यते अत्र चैव दोषो भवति उगितो ह्येषा परा नदी इत्यत्र दोषः भवति ऐषुमति तरायां च प्राप्नोति ऐषुमति तरायाम् अत्र प्राप्नुयात् तथा अत्र अर्थात वैकल्पिकं ह्रस्वम् अत्र प्राप्नुयात् ह्रस्वः वैकल्पिकः ह्रस्वः अत्र प्राप्नुयात् उगितो या परा विहिता उगित एषा विहिता अत्र तु न भवति उगित इत्येवं या विहिता तस्यैव ग्रहणं स्यात् एवमपि भोगवती तरायां दोषः भवति भोगवती तरा अत्र वैकल्पिकत्वं भवति तस्मात् उगितः या नदी उगितः या विहिता नदी उभयोः अत्र विज्ञापनं क्रियते तो एवं विज्ञायमाने शातनितरायाम् अत्र दोषः तु स्यादेव तर्हि अत्र कः विचारः अत्र करणीयः तदा उच्यते अत्रापि सिद्धं तु युगोरनुनासिकत्वात् सिद्धमेतत् कथम् अत्र युगु घटकयोः युगु इत्यत्र उकारस्य अनुनासिकत्वं नाङ्गीक्रियते अपितु वकारस्य अनुनासिकत्वं क्रियते तेन सर्वेपि दोषाः परिहृताः भवन्ति सिद्धं तु युगोरनुनासिकत्वात् सिद्धमेतत् कथं यकार वकारयोः एव इदम् अनुनासिकयोः अत्र अनुनासिकत्वेन यकार वकारयोः अनुनासिकत्वम् अंगीक्रियते न तु उकारस्य अंगीक्रियते सन्ति हि यणः सानुनासिका नरुनासिकाश्च यतो हि यणः यण इत्युक्ते या वा ला एतेषां ग्रहणं भवति न तु रेफस्य यतो हि तत्र भाष्यकारः एकत्र कथयति रेफोष्मणां सवर्णाः न सन्ति रेफस्य स स ह एतेषां सवर्णाः न भवन्ति एवं रीत्या अत्र यणः सानुनासिका यणः इत्युक्ते रेफ रहिताः यण प्रत्याहार घटिताः
यावल इति वर्णः सानुनासिका भवन्ति निर्नासिकाश्च भवन्ति अतएव त एव अत्र अनुनासिकाः क्रियन्ते। अत्र कश्चन कैयटस्य विचारः सिद्धं तु योरनुनासिकत्वात् इति वचनं कस्य भाष्यकारस्य अथवा वार्तिककारस्य। अत्र एतद् विषये विचारेण कैयटः कथयति भाष्यकारीयम् इदं वाक्यम् इत्याहुः। केचन कथयन्ति एतद् वाक्यं सिद्धं तु योरनुनासिकत्वात् एतद् भाष्यकारीयं वाक्यं वर्तते। अन्ये तु अनुनासिक परत्वाद् इति वाक्यमेव अनेन व्याख्यातम् इत्याहुः। अन्ये कथयन्ति यत् एतद् व्याख्यानं यद् वर्तते तत् पृथक्तया अत्र एतत् वार्तिकं नास्ति अपितु अनुनासिक परत्वात् सिद्धम् इति यद् वाक्यं वर्तते पूर्वं वाक्य तत्र वार्तिककारस्य तस्यैव व्याख्यानम् एतद् वर्तते सिद्धं तु योरनुनासिकत्वात् इति। अन्ये तु अनुनासिक परत्वात् इति वाक्यमेव अनेन व्याख्यातम् इत्याहुः। अनुनासिक परत्वात् इत्यस्य अत्र परशब्दः अत्र प्रधानवाची अनुनासिक प्रधानत्वात् इति तस्य अर्थः। अर्थात् अनुनासिक यणौ युवु इह अनुकृतौ इति अत्र कुत्रापि अतिव्याप्तिर्नास्ति। यह युवु इति अनुनासिक यणौ अनुकृतौ इति अतिप्रसंगाभावः। उकारस्तु निरनुनासिक एव तो निरनुनासिकत्वात् तत्र न कश्चन दोषः। तो एवं रीत्या अत्र तथा विचारः भवति। अत्र नागेशस्यापि कश्चन विचारः भवति एतस्मिन्नेव विषये। केचित्तु यु शब्दः शब्दे उकारः उच्चारणार्थः वस्तु केवल एव विभक्त्या तत्र विभक्त्यचैवोच्चारणे सहाय संपादनात् तत्र प्रत्ययेषु उकार एव उच्चारणार्थः एवं च अंगाधिकारात् अंगसंज्ञा निमित्तयोः आदेश विधानात् अतिप्रसंगाभावेन व्योरनुनासिकत्व प्रतिज्ञाफलं चिन्त्यम् इति वदन्ति केचन। तत्र खण्डयति तन्न विषय उच्चारणार्थानामपि इस संज्ञायाः तस्लोपैति सूत्रे उक्तत्वात् तस्मात् अनुनासिक यण विशिष्टयोः युवोः इभावादेशौ इति भाष्य तात्पर्य। तात्पर्यं किम् आयातम् अत्र अनुनासिक यण विशिष्टयोः युवोः इमौ आदेशौ अर्थात् तत्र यु घटकः यः उकारः भू घटकः यः उकारः सः अनुनासिकः इति केषाञ्चित् मतं तन्न। यतोहि अनुनासिकस्यापि उकारस्य इत्संज्ञा भवति तदनन्तरं लोपः भवति स्वतः निवृत्तिर्न भवति तत्र उच्चारणार्थकानाम् अचामपि इति भाष्य सिद्धान्तः विशेषतः नागे सिद्धान्तः इत्यस्मिन् विषये। अतः यु इति यद् भाष्यकारस्य कथनं वर्तते सन्ति यणः सानुनासिकाश्च अत्र यणः एव अत्र सानुनासिकः अत्र इकारयोः उकारयोः अनुनासिकयोः ग्रहणं वर्तते इत्येव सिद्धान्तः। अतएव उकार यकार वकारयोः इदम् अनुनासिकयोः हि ग्रहणं सन्ति यणः सानुनासिकः अनुनासिकश्च तेन उकारस्य अनुनासिकत्वं स्वतः भाष्य तात्पर्येण सिद्ध्यति। अतः एतदेव अत्र तात्पर्यं भवति अनुनासिक परत्वात् इत्यस्यापि। अर्थात् अनुनासिकः
अनुनासिक परत्वात् इत्यस्य तत्रापि यद् उक्तं वर्तते अत्र यत् अत्र अनुनासिक प्रधानत्वात् अनुनासिकः प्रधानः ययोः युगु शब्दयोः सः अनुनासिक परः परः इत्यस्य प्रधान इत्यर्थः। यथा पूर्वम् अत्र भाष्यकारः विपसेदे परं कारणम् इति सूत्रे परशब्दः इष्टवाची इति उक्तवान्। यथा व्याख्यानम् अत्रापि तस्यैव जातं तद्रीत्या अत्र वदामः अनुनासिक परत्वात् इत्यस्य अनुनासिक प्रधानत्वात्। अत्र प्रधानत्वम् अत्र यकार वकारयोः अत्र वर्तते, अतः तयोः अनुनासिकत्वं न तु उकारस्य इत्येव रूपेण एतस्य सम्यक्तया विचारः इति सूत्रस्य भगवता भाष्यकारेण विहिता कैयटेन तथैव नागेशभट्टेनापि अत्र शोभनः विचारः प्रकटितः येन अस्माकं समेषां तत्र सम्यक् लाभः जायते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु।